नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतते नमो नमः सस्पिञ्जराजक्षिधीमते पतीनां पतते नमो नमः बभ्रजातव्याधितेन्नानां पतते नमो नमः हरिकेशालोपवीरिणे भक्तानां पतते नमो नमः भवस्येत्ते जगदापतये नमो नमः रुद्राजाधिदाविने क्षेत्राणां पतते नमो नमः सूतायागत्यारमणानां पतते नमो नमः रोहितायुक्तपतते वृक्षाणां पतते नमो नमः मन्त्रणे वाणिजालकक्षाणां पतते नमो नमः भुवन्तरे वारिवत्सदायौषधीनां पतते नमो नमः उच्चैरस्फोटानां पतते नमो नमः सुनवीतायथापते सत्त्वनां पतते नमः नमस्तगमानागिने व्याधिन आव्याधिनीनां पतते नमो नमः कपुभाय निषङ्गिने तेनानां पतते नमो नमो निषङ्गिने इषुपते तस्कराणां पतते नमो नमो भञ्जते परिभञ्जते स्थायूनां पतते नमो नमो निचेदमे वदजराजारण्यानां पतते नमो नमः सर्गाविद्भोजितानं सद्भ्योमुन्नतां पतते नमो नमो श्रीमद्भ्यो नत्तज्जरभ्यप्रगन्धानां पतते नमो नमः उष्णीजने गिरिजनानिगुलिजानां पतते नमो नमः युषुमध्यो तद्वादिभ्यश्च वो नमो नमः आदित्यानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आदित्यभ्यश्च वो नमो नमोऽस्यभ्यो दिव्यभ्यश्च वो नमो नमः आसीनेभ्यश्च